वयं व्याकरणेन परिचिताः स्मः। प्रायः कतिपय व्याकरणांशान् पठितवन्तः अपि। अस्तु, अस्मिन् वर्षे अस्मिन् संवत्सरे अयं सुअवसरः लब्धः। साहित्येपि अस्माकं तत्र चिन्तनं भवेत्। साहित्यम् अपि वयं परिशीलयामः। एतदर्थम् अयं विषयः प्रस्तावितः। वर्गारम्भात् प्राक् मङ्गलाचरणं कृत्वा वयं प्रविशामः विषयम्। ॐ ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे। अस्मद्गुरुभ्यो नमः। अस्मत्परमगुरुभ्यो नमः। अस्मत्सर्वगुरुभ्यो नमः। अस्तु, साहित्यं तत्र अस्माकं यत् संस्कृतवाङ्मयम् अस्ति, संस्कृतवाङ्मये शास्त्राणां बह्व्यः विधाः सन्ति। तत्र वेदाः, वेदानाम् अङ्गानि सन्ति, उपाङ्गानि सन्ति, उपवेदाः सन्ति। अस्तु, बहवः तत्र विधाः सन्ति, बहुविधशास्त्राणि सन्ति। तत्र एकं साहित्यम् अस्ति। साहित्यम् इत्युक्ते शब्दार्थौ सहितौ काव्यम् इति आचार्याः वदन्ति। तत्र यावन्ति अपि शास्त्राणि सन्ति उपदेष्ट्रीणि भवन्ति, उपदेशं प्रयच्छन्ति शास्त्राणि इति अस्ति। परन्तु उपदेशप्रदानशैली शास्त्राणां भिन्ना भिन्ना भवति। यथा वेदादिशास्त्राणि, वेदादिशास्त्राणाम् उपदेशशैली कीदृशी अस्ति? प्रभुसंहिता अस्ति। यथा राज्ञाम् आदेशः अस्ति तर्हि परिपालनीयः एव, तत्र शब्दस्य प्राधान्यम् अस्ति। एषा राजाज्ञा अस्ति। राजाज्ञा तात्पर्यरूपेण न भवति, यथा राज्ञा उक्ता तथैव भवति। राजाज्ञा शब्दप्रधानं, शब्दाः प्रधानत्वेन भवन्ति तत्र। तदनन्तरं पुराणादिशास्त्राणि सन्ति। वेदानां ये अर्थाः सन्ति, वेदस्य तात्पर्यं स्वयं वयं ज्ञातुं न शक्नुमः। अतः स्मृतीतिहासपुराणैः वेदार्थं समुपबृंहयेत्। इतिहासपुराणाभ्यां वेदं समुपबृंहयेत्। बिभेत्यल्पश्रुताद् वेदो मामयं प्रहरिष्यति इति श्लोकः अस्ति। वेदः अस्ति पुरतः, अहं संस्कृतं जानामि, व्याकरणांशान् किञ्चित् जानामि इति कृत्वा साक्षात् तत्र वेदार्थः न करणीयः, तथा आज्ञा नास्ति। कथं वेदार्थः स्वीकरणीयः इति चेत् स्मृत्यादिभिः यथा प्रतिपादितं, पुराणैः यथा प्रतिपादितं, इतिहासग्रन्थैः तथा श्रीरामायणं, श्रीमन्महाभारतम् इत्यादि ग्रन्थैः यथा प्रतिपादितं तदनुगुणं वेदार्थः करणीयः इति आचार्याणाम् आज्ञा अस्ति। अस्तु, तर्हि पुराणादीनि यानि शास्त्राणि सन्ति तैः वेदार्थः उच्यते, यतः वेदेषु सर्वविधज्ञानम्। अतः वेदस्थं ज्ञानं पुराणादीनि शास्त्राणि कथामाध्यमेन, चरित्रादिमाध्यमेन बोधयन्ति, वर्णयन्ति। तेषां या शैली अस्ति सा सुहृत् संहिता उपदेशशैली भवति। सुहृत् संहिता इत्युक्ते, सुहृत् शब्दस्य अर्थं जानन्ति? सुहृत् नाम मित्रं। तादृशः कश्चन जनः यः अस्माकं हितं वाञ्छति, हितं साधयति। अस्तु, तर्हि सुहृत् संहिता उपदेशशैली सम्यक् भवति, परन्तु सा आज्ञा अथवा तद् वचनं परिपालनीयम् एव इति अस्माकं मतिः न भवति। पुराणादीनि शृणुमः,
कथाः शृणुमः, परन्तु ततः सर्वदा ग्रहीतव्यम् एव इति अस्माकं मतिः न भवति एकम्। अन्यत् तत्र अर्थवादः अधिकः भवति, नाम अर्थस्य अधिकं प्राधान्यं भवति, शब्दापेक्षया अर्थस्य प्राधान्यं। वेदादिषु शब्दस्य प्राधान्यम् अस्ति, पुराणादिषु अर्थस्य प्राधान्यम् अस्ति। अतः एषा शैली सुहृत् संहिता उपदेशशैली। तृतीया उपदेशशैली भवति कान्ता संहिता। कान्ता संहिता इत्युक्ते कान्तः अथवा कान्ता प्रिया, पत्नी, भार्या इति रूपेण, पतिः इति रूपेण। आम्, तया या उपदेशः दीयते तत्र शब्दः अपि प्रधानं भवति, अर्थः अपि। पूर्णतया हितसाधकं भवति तद्वचः। तादृशी शैली काव्यानाम् अस्ति, यत्र मनः मोदते, शब्दचमत्कृतिः अपि अस्ति। कवयः श्लोकान् ग्रथन्ते, ते कवयः तत्र चित्रबन्धादिमाध्यमेन, सर्गबन्धादिमाध्यमेन श्लोकचमत्कृतिम् अपि दर्शयन्ति। यत् वस्तुतथ्यम् अस्ति, बोधनीयः यः विषयः, तमपि वर्णयन्ति। अतः एतत् यत् काव्यम् अस्ति, एतत् काव्यं कीदृश्यां शैल्याम् अस्ति? कान्ता संहित उपदेशशैल्यां वर्तते। अस्तु, बहुविधानि काव्यानि तत्र वयं महाकाव्यम् इति वदामः, खण्डकाव्यम् इति वदामः। अस्तु, बहुविधानि लघुकाव्यं भवति, बहुविधानि काव्यानि सन्ति। तत्र अस्माभिः पठ्यमानम् इदं यत् काव्यम् अस्ति, तत् कीदृशं काव्यम्? एतत् महाकाव्यम् अस्ति। शिशुपालवधम् इति अस्य नामकरणम्। तत्र महाकविः माघः, घण्टामाघः इति अस्य उपाधिः वर्तते। महाकविः माघः, तस्य यशः शरीरम् अस्ति शिशुपालवधम् इति आचार्याः आमनन्ति। अस्तु, यशः शरीरम् इत्युक्ते निरन्तरं तिष्ठति, नाम मृत्योः परम् एतत् शरीरं न भवति, परन्तु यशोरूपेण तस्य अस्ति अस्तित्वम्। अतः यशः शरीरम् एतत् शिशुपालवधम् इति महाकाव्यम्। अत्र 20 सर्गाः सन्ति। तत्र काव्येषु बृहत्त्रयी इति संज्ञा अस्ति। बृहत्त्रयी इत्यत्र, त्रयी शब्दस्य अर्थं जानन्ति? वेदानां कृते त्रयी शब्दः प्रयुज्यते, परन्तु तस्य सामान्यः अर्थः कः? त्रयः अवयवाः यस्मिन्। तर्हि सा त्रयी। बृहत्त्रयी इत्युक्ते बृहत् काव्यानि, त्रीणि काव्यानि। कानि कानि? अत्र बृहत्त्रय्यां रघुवंशमपि नास्ति। किरातार्जुनीयं, शिशुपालवधं, तदनन्तरं नैषधीयचरितम् इति त्रीणि। बृहत्त्रय्याम् एतानि महाकाव्यानि सन्ति। किरातार्जुनीयं महाकवेः भारवेः रचना अस्ति। किरातार्जुनीयम् इति, तत्रापि महाभारतात् एव कथांशः स्वीकृतः। नैषधीयचरितं श्रीहर्षस्य महाकाव्यम् अस्ति। महाकवेः माघात् परं तस्य रचना अभवत्। एतत् शिशुपालवधं बृहत्त्रय्यां मध्ये विराजते, अतः मध्यमणिः अपि वदामः। शिशुपालवधं किम् अस्ति? मध्यमणिः वर्तते। अस्तु, तर्हि अस्य रचयिता महाकविः माघः, सः घण्टामाघः इति उपाधिना विभूषितः अस्ति। प्रखरपाण्डित्यम् अस्य कवेः वर्तते।
एकः श्लोकः प्रसिद्धः अस्ति, उपमा कालिदासस्य भारवेरर्थगौरवं दण्डिनः पदलालित्यं माघे सन्ति त्रयो गुणाः। कालिदासस्य यः गुणः, यद् वैशिष्ट्यम्, उपमायाः अधिकः प्रयोगः, दण्डिनः तत्र वैशिष्ट्यं किमस्ति, पदलालित्यं, तत्र अनुप्रासादिमाध्यमेन, तदनन्तरं भारवेः किमस्ति, अर्थगौरवं, प्रत्येकस्मिन् श्लोके विशिष्टार्थस्य प्रतिपादनम्। एतत् गौरवत्रयमपि कुत्र अस्ति, महाकवौ माघे अस्ति। अतः महाकवेः माघस्य अत्यधिकं वैशिष्ट्यं वर्तते। यदि तत्र शिशुपालवध काव्यं पठामः, पश्यामः तत्र, तर्हि महाकवेः माघस्य सर्वविध शास्त्रेषु गतिः, सम्यक् गतिः तत्र अवलोक्यते। व्याकरणं स्यात्, दर्शनशास्त्राणि स्युः, अन्यत् तत्र सामान्यशास्त्राणि भवन्ति खलु, पशुविध सम्बन्धी, अश्व, हस्ति इत्यादीनां सर्वेषां विषये सः ज्ञाता अस्ति इति अवलोक्यते। एतत् नैपुण्यम् अस्ति महाकवेः माघस्य। अस्य एतद् विशिष्टं काव्यं शिशुपालवधम्। शिशुपालः कः आसीत्, कृष्णस्य शत्रुः आसीत्, परन्तु सम्बन्धी अपि आसीत्, पितृव्यायाः पुत्रः। अस्तु, तस्य सम्बन्धी आसीत्। पूर्वस्मिन् जन्मनि कः आसीत्, प्रथमं तदनन्तरं क्षम्यतां, रावणः। रावणत्वेन यदा सः आसीत्, तदा सः भगवत्याः सीतायाः अपहरणं कर्तुं चेष्टितवान्। परन्तु अस्मिन् जन्मनि किं भवति, भगवत्या रुक्मिण्या सह शिशुपालस्य उद्वाहः प्रस्तावितः, परन्तु भगवान् पूर्वमेव आगत्य भगवतीं स्वीकरोति। अस्तु, सः शिशुपालः। तस्मिन् वीर्यम् आसीत्, परन्तु बुद्धिबलम् अधिकं नासीत्, दुष्टता अस्ति। अतः तस्य कारणेन समाजे दूषणम् अधिकं जायमानम् आसीत्। तद्दृष्ट्वा देवताः देवर्षिं नारदं प्रार्थितवन्तः। अतः देवर्षिः नारदः तदानीं भगवतः श्रीकृष्णस्य समक्षम् आगत्य शिशुपालवधस्य प्रस्तावं तत्र करोति। अस्तु, इतः आरम्भः वर्तते। तत्र श्रीमन्महाभारते पश्यामः चेत् प्रायः 11 अध्यायेषु वर्णनम् अस्ति। 11 अथवा 13 अध्यायेषु वर्णनम् अस्ति। तत्र श्रीमद्भागवते पश्यामः चेत् एकस्मिन् अध्याये अस्ति। अस्तु, परन्तु तावान् विषयः 20 सर्गेषु वर्णितवान् महाकविः माघः। वस्तुतः वीररसस्य प्राधान्यम् अस्ति अस्मिन् काव्ये, परन्तु मध्ये गत्वा शृङ्गाररसस्यापि अधिकं वर्णनं पश्यामः। दिनत्रयात्मकः समयः, अधिकं तु वयं न पठितुं शक्नुमः, परन्तु प्रवेशः अस्मिन् ग्रन्थे अस्माकं भवेत्। इतः परम् अस्माकं पार्श्वे पुस्तकम् अपि अस्ति, तत्र व्याख्याः ग्रन्थाः अपि सन्ति। तेषां साहाय्येन इतोपि वयम् अध्ययनं करिष्यामः एव इति अस्माकं विश्वासः। मुख्या या व्याख्या अस्ति शिशुपालवधस्य, सा सर्वङ्कषा इति व्याख्या अस्ति। मल्लिनाथस्य व्याख्या अस्ति, सर्वङ्कषा, उत्तमा व्याख्या अस्ति।
एका तत्र सन्देहविषौषधिः इत्यपि व्याख्या अस्ति। तत्र वल्लभदेवाचार्यैः कृतः। अस्तु, परन्तु तत्र सर्वं कषा व्याख्या बहु प्रामाणिकी वर्तते। व्याख्या सहयोगेन वयं अत्र प्रविशामः। यस्य कस्यापि ग्रन्थस्य आरम्भः भवति, प्रथमं किं कार्यं क्रियते? मङ्गलाचरणं क्रियते। मङ्गलस्य आचरणं, किमर्थं मङ्गलाचरणं करणीयम् इति? समाप्तिकामो मङ्गलम् आचरेत् इति वाक्यम् अस्ति खलु। ग्रन्थस्य निर्विघ्नता परिसमाप्त्यर्थं मङ्गलम् आचरन्ति, मङ्गलपद्यम् आदौ निबध्नन्ति ग्रन्थकाराः। सत्यं तथा अस्ति। तत् मङ्गलाचरणं कतिविधं भवति? त्रिविधं। के? नमस्कारात्मकम्, आशीर्वादात्मकं, वस्तुनिर्देशात्मकं। यत्र इष्टदेवता नमस्कारः अस्ति तत् मङ्गलं नमस्कारात्मकम्। अनेन ग्रन्थमाध्यमेन पाठकानां मङ्गलं भूयात् इति कामयते ग्रन्थकारः, तर्हि आशीर्वादात्मकः। वस्तुनिर्देशात्मकः इत्युक्ते अहम् एतादृशस्य ग्रन्थस्य यत्र इमे विषयाः भविष्यन्ति, एतादृशं ग्रन्थम् अहं चयामि इति अस्ति चेत् तदा किं भवति? वस्तुनिर्देशात्मकः, वस्तुनः निर्देशः भवति। भवन्तः कस्यचित् ग्रन्थस्य मङ्गलं पद्यं स्मरन्ति? वागार्थाविव सम्पृक्तौ वागार्थप्रतिपत्तये। तर्हि पार्वती परमेश्वरौ अत्र नमस्कारात्मकं मङ्गलाचरणम् अस्ति। वैयाकरणसिद्धान्तकौमुद्याः मङ्गलपद्यमस्ति। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। अत्र नमस्कारः अपि अस्ति, वस्तुनिर्देशः अपि अस्ति। एकमेव भवेत् इति नावश्यकता। अस्तु, त्रिविधमपि भवितुम् अर्हति। परन्तु महाकवेः माघस्य एतद् विशिष्टमहाकाव्यं, तत्र प्रथमपद्यं पश्यामः। एकवारं भवन्तः पठन्तु। कः भवत्सु कः पठितुम् इच्छति? श्रिया महोदय, पुस्तकं नास्ति? मङ्गलपद्यम् आं पठतु महोदय। तद् व्याख्यायाः तत्र काव्यस्य प्रथमपद्यं श्रियः पतिः, श्रियः पतिः श्रीमती शासितुं जगत् इतः आरभ्य अस्ति। आम्, किञ्चित् उच्चैः वदति वा भगिनी? वसन् ददर्शावतरन्तमम्बरात् हिरण्यगर्भाङ्गभुवं मुनिं हरिः। अस्तु, श्रियः पतिः श्रीमती शासितुं जगत् जगन्निवासो वसुदेव सद्मनि वसन् ददर्शावतरन्तमम्बरात् हिरण्यगर्भाङ्गभुवं मुनिं हरिः। एवं वाचनं भवति श्लोकस्य। अत्र अन्वयरचना इति वयं जानीमः खलु। यत्किमपि पद्यं पुरतः भवति, पद्येषु छन्दोबद्धतां संसाधयितुं पदानाम् इतस्ततः संस्थापनं भवति। अस्तु, यदा तस्य तात्पर्यं वक्तव्यम्, अर्थः करणीयः, तर्हि अन्वयः क्रियते। अन्वयः नाम परस्परसम्बद्धानां पदानां क्रमेण कथनम्। अस्तु, तर्हि एतत् पद्यम् अस्ति। अत्र
अन्वयः करणीयः चेत् प्रथमं कर्तृपदं किम् अस्ति इति अवगन्तव्यम्। क्रियापदं किम् अस्ति, कर्तृपदम् अथवा क्रियापदं किम् अस्ति इति अवगन्तव्यम्। अत्र किम् अस्ति, भवन्तः कर्तृपदं क्रियापदं वा दृष्टवन्तः वा? अत्र किम् अस्ति? ददर्श इति क्रियापदं। ददर्श, ददर्श इति कः लकारः? लिट् लकारः। ददर्श, यदा क्रियापदम् अस्ति कर्तृपदमपि तत्र आयाति। कः अस्ति कर्ता? हरिः। हरिः ददर्श। अधुना हरिः इत्यस्य विशेषणरूपेण अन्यानि अपि पदानि सन्ति। कीदृशः हरिः? श्रियः पतिः हरिः। पुनः कीदृशः हरिः? जगन्निवासः हरिः। श्रियः पतिः, जगन्निवासः हरिः। कीदृशः? पुनः कीदृशः? वसुदेव सद्मनि, श्रीमती वसुदेव सद्मनि वसन् श्रियः पतिः जगन्निवासः हरिः ददर्श। किमर्थं वसन्? तत्र वसुदेव सद्मनि किमर्थं वसन्, किमर्थं वसति तत्र इति प्रश्नः। किं शासितुं? जगत् शासितुं। जगत् शासितुं श्रीमती वसुदेव सद्मनि वसन् श्रियः पतिः जगन्निवासः हरिः ददर्श। किं ददर्श? मुनिं ददर्श। कीदृशं मुनिं ददर्श? हिरण्यगर्भाङ्गभुवम्। हिरण्यगर्भाङ्गभुवं मुनिं ददर्श। कीदृशः आसीत्? कीदृश्यां स्थितौ ददर्श? अम्बराद् अवतरन्तम्। अस्तु, अम्बराद् अवतरन्तम्। अवतरन्तम् इति कीदृशं पदं? शत्रन्तं पदम् अस्ति। अम्बराद् अवतरन्तं हिरण्याङ्गभुवं मुनिं श्रीहरिः ददर्श। अधुना एकवाक्येन वदामः। वदन्तु, भगिनी वदति, वदतु। जगन्निवासः हरिः श्रीमती वसुदेव सद्मनि शासितुं हिरण्यगर्भाङ्गभुवं चिता जगत् शासितुं श्रीमती वसुदेव सद्मनि वसन् श्रियः पतिः जगन्निवासः हरिः अम्बरात् अवतरन्तं हिरण्याङ्गभुवं मुनिं ददर्श। हिरण्यगर्भाङ्गभुवं मुनिं ददर्श। एतद् वाक्यमस्ति। नाम साक्षात् अत्र विषये प्रवेशः। भगवान् श्रीहरिः एतादृशं मुनिं ददर्श। तर्हि अत्र इष्टदेवता नमस्कारात्मकं, वस्तुनिर्देशात्मकं, आशीर्वादात्मकं किमपि मङ्गलाचरणं न भाति। सामान्यदृष्ट्या न भाति। परन्तु इतः पूर्वं किरातार्जुनीये अपि तत्र भारविना एतादृशी परंपरा आरब्धा यत् साक्षात् देवतावाचक शब्दानां प्रयोगादेव मङ्गलं कुर्वन्ति ग्रन्थकाराः। अस्तु, तर्हि अत्रापि किम् अस्ति? साक्षात् श्रीशब्दस्य प्रथमम् उल्लेखः अस्ति। श्रीशब्दस्य प्रथमम् उल्लेखः अस्ति इति कारणेन अत्र मङ्गलपद्यम् अपि एतत् अस्ति। तत्र एकं पद्यम् अस्ति। देवतावाचकाः शब्दाः ये च भद्रादिवाचकाः ते सर्वे नैव निन्द्याः स्युः लिपितो गणतोऽपि च। देवतावाचकाः ये शब्दाः ते मङ्गलवाचकाः एव भवन्ति। भद्रादिवाचकाः तत्र यद्यपि काव्यपरम्परायां भारविणा आरब्धा इयं परम्परा इति मन्यते, परन्तु अस्माकं व्याकरणपरम्परायां पश्यामः चेत् अस्माकं तत्र मङ्गलाचरणम् आचार्यः कथं करोति? वृद्धिरादैच् इति मङ्गलवाचकं
पदम् अस्ति। तत्र महाभाष्येऽपि अथ शब्दानुशासनम् इति अस्ति। परन्तु काव्यपरम्परायां महाकविना भारविना एषा परम्परा आरब्धा इति मन्यन्ते। अस्तु, अत्र देवतावाचकः शब्दः श्री भद्रवाचकोऽपि अस्ति सः शब्दः, अतः तस्य पाठेन एतत् मङ्गलपद्यं वर्तते इति ज्ञायते। भगवतः विशेषणं किम् अस्ति? श्रियः पतिः। श्रियः पतिः भगवान् श्रीकृष्णः अधुना तु रुक्मिणीपतिः अस्ति। रुक्मिणीपतिः अस्ति। किमर्थं श्रियः पतिः इति विशेषणम् इति चेत् श्रीः एव रुक्मिणीरूपेण अवातरत्। राघवत्वे भवत्सीता रुक्मिणी कृष्ण जन्मनि इति विष्णुपुराणे अस्ति पंक्तिः। अस्तु, तर्हि भगवती एव रुक्मिणीरूपेण तत्र प्रादुरभूत्, अतः एव श्री इत्युक्ते रुक्मिणी इति पर्यायवाची शब्दौ। श्रियः पतिः कीदृशः श्रियः पतिः इति चेत् जगन्निवासः। पुनः जगत् शासितुम् अधुना कुत्र वर्तते? वसुदेव सद्मनि जगन्निवासः। जगन्निवास शब्दस्य कः अर्थः? निवासः यस्य, जगन्निवासः, अथवा जगत् निवसति यस्मिन् सः जगन्निवासः। उभयतापि भवितुम् अर्हति। तर्हि सर्वोऽपि जगत् यत्र निवसति सः भगवान् अधुना कुत्र अस्ति? वसुदेव सद्मनि वसन्। तर्हि किमर्थं तथा इति चेत् शासितुं जगत्, जगत् शासितुं तत्र वसुदेव सद्मनि अस्ति। पालयितुं, पालयितुं नाम शासितुं नाम केवलं पालयितुं नाम नियमपूर्वकं शासितुम् इति तात्पर्यम्। अस्तु, धर्म परिपालनार्थं। तर्हि वसुदेव सद्मनि सः जगत् शासितुं दुष्टनिग्रह शिष्टानाम् अनुग्रहार्थं दुष्टानां निग्रहार्थं च अत्र वसन् वसुदेव सद्मनि वसुदेवस्य गृहं वसुदेव पूर्वस्मिन् अवतारे भगवान् तत्र कश्यप आदित्योः पुत्ररूपेण वामनरूपेण आगतवान्। तौ एव अधुना तत्र अतः कश्यपस्य इति व्याख्याकारः वसुदेवस्य नाम कश्यपस्य इति व्याख्यां करोति। अस्तु, तस्य वेश्मनि कृष्णरूपेण तिष्ठन् हरिः एव कृष्णरूपेण तिष्ठन्। साक्षात् श्रीकृष्ण इति नामोच्चारणम् अत्र न कृतं। कृष्णरूपेण वसुदेव सद्मनि अधुना वसन् श्रीहरिः किं ददर्श? हिरण्यगर्भाङ्गभुवं मुनिं ददर्श। हिरण्यगर्भः कः? ब्रह्मा, ब्रह्मदेवः। तस्य अंगभूः नाम अंगाद् जायते भवति इति अंगभूः। तर्हि सामान्यतः तत्र तनुजः इति प्रयोगः भवति खलु, परन्तु भगवान् तत्र देवर्षिः नारदः इति भागवतं पश्यामः चेत् उत्संगात् नारदो जज्ञे इति अस्ति। तर्हि तदपि तत् शरीराङ्गम् अस्ति, तस्मात् प्रादुर्भूतः। अतः हिरण्यगर्भाङ्गभूः श्रीनारदः हिरण्यगर्भाङ्गभुवम्। अधुना नारदः इति कुत्रापि न लिखति, केवलं हिरण्यगर्भाङ्गभुवं मुनिं ददर्श इत्येव स्पष्टं। प्रथमपद्यम् अत्र मङ्गलमपि अस्ति, विषये प्रवेशः अपि अस्ति। अस्तु, यदा साहित्यदृष्ट्या वयं पश्यामः चेत् तत्र छन्दः किम्, अलङ्कारः कः इत्यपि ज्ञातव्यं भवति। छन्दः नाम तत्र शार्दूलविक्रीडितं
वंशस्थं द्रुतविलम्बितम् इत्यादीनि छन्दांसि सन्ति खलु। तत्र कानिचन छन्दांसि वैदिकछन्दांसि भवन्ति, वेदे प्रयुज्यन्ते, कानिचन तत्र लोकेपि काव्यादिषु प्रयुज्यन्ते। अस्तु, तानि छन्दांसि, तेषु छन्दस्सु आचार्याः वदन्ति महाकविना माघेन प्रायः षट्चत्वारिंशतः छन्दसां प्रयोगः कृतः, वैदुष्यं प्रदर्शितम् एवम् इति वदन्ति। अस्तु, तर्हि अत्र किं छन्दः अस्ति? वंशस्थम् इति छन्दः। वंशस्थछन्दसः लक्षणम् अस्ति जतौ तु वंशस्थमुदीरितं जरौ। जतौ गणैः परिचिताः सन्ति। यमाता राजभानसलगम् इति गणाः सन्ति। तर्हि जगणः, जगणे किं किम् आयाति? जभान, जभान मध्ये दीर्घाक्षरं भवति, लघु गुरु लघु इति भवति। तगणे ताराज, तगणः इत्युक्ते ताराज, गुरु गुरु लघु। तथा अत्र तदनन्तरं जरौ, जरौ इत्युक्ते जगणः, तदनन्तरं रगणः, रगणः इत्युक्ते राजभा इति अस्ति। एकं वाक्यम् अस्ति, यमाता राजभानसलगम्। भगिन्याः प्रथमवारं श्रुतं वा एतत् वाक्यं भगिनी? तां भगिनीं पृच्छामि। सम्यक्। भगिनीं भवत्याः नाम भगिनी? कविता। भवती तु कविता एव अस्ति। तर्हि छन्दः परिचितः स्यात्। वंशस्थलक्षणं, वंशस्थछन्दः अत्र वर्तते। यथा छन्दो लक्षणम् उक्तं तथा अत्र अस्ति न वा? अत्र पश्यन्तु, श्रियः पतिः, श्रियः पतिः श्रीमती शासितुं जगत्। अत्र श्रियः प, श्रियः प, श्री इति लघु, यः, यः इति गुरु, तत्र विसर्गः अस्ति। तदनन्तरं प इति लघु, तर्हि जभान जगणः। तदनन्तरं तिः श्रीम, तिः इति गुरु, श्री इति गुरु, म इति लघु, ताराज, जगणः तगणः। तदनन्तरं पुनः जगणः, ती शासि, लघु गुरु लघु, जगणः। तदनन्तरं रगणः, राजभा, तुम इति रा, गुरु। तदनन्तरं ज इति लघु, गत् इति गुरु। अन्ते, अन्ते स्वतः एव गुरु भवति, अन्ते स्वतः एव गुरु भवति। अस्तु, तत् एकः पादः समाप्तः। छन्दसः लक्षणं प्रत्येकस्य पादस्य भवति। तर्हि एकस्मिन् पादे एते गणाः भवेयुः। अयं विषयः स्पष्टः वा सर्वेषां भगिनी? विषयः स्पष्टः। अत्र वंशस्थम् इति छन्दः वर्तते। वंशस्थछन्दसि जगण तगणः, पुनः जगणः, अनन्तरं रगणः, एते गणाः भवन्ति। अस्तु, अधुना वयं दृष्टवन्तः एते गणाः अत्र सन्ति, यथा प्रथमपादे तथैव अन्येषु पादेषु अपि। अतः वंशस्थवृत्तम् अस्ति। तदनन्तरम् अलङ्कारस्य चर्चां कुर्वन्ति। अत्र कः अलङ्कारः इति लिखति, अधिक अलङ्कारः अस्ति, अधिकप्रभेदः अलङ्कारः। अलङ्कारः इत्युक्ते यथा अलङ्कारधारणं वयमपि कुर्मः, किमर्थं? सौन्दर्यवर्धनार्थम्। उपकुर्वन्ति तं सन्तं येङ्गद्वारेण जातुचित् हारादिवदलङ्काराः
तेऽनुप्रासोपमादयः इति अस्ति। अनुप्रास उपमादयः ये अलङ्काराः सन्ति ते किं कुर्वन्ति? रसं वर्धयन्ति, उपकुर्वन्ति। अतः अलङ्कारः आवश्यकः, यथा अस्माकं कृते तथैव काव्येषु अपि आवश्यकः। अत्र अलङ्कारः अस्ति। कः अलङ्कारः इत्युक्ते अत्र अधिक अलङ्कारः वर्तते। अधिकालङ्कारः इत्युक्ते आधार आधेययोः आनुरूप्यं यत्र न दृश्यते तत्र अधिकालङ्कारः। श्लोके अस्माभिः पठितं जगन्निवासः हरिः अधुना कुत्र वसन्? वसुदेव सद्मनि वसन्। जगन्निवासः अस्ति। तावत् बृहत् वस्तु वसुदेव सद्मनि कथं वसितुं शक्नोति? न शक्नोति खलु। तर्हि आधार आधेययोः आनुरूप्यं नास्ति अत्र, अतः अधिकः अलङ्कारः वर्तते इति वदन्ति। तदनन्तरम् अत्र श्रियः पतिः श्रीमति शासितुं जगत् जगन्निवासो। अत्र किमस्ति? वारद्वयं जगत् जगत् इति पाठः वर्तते। श्रीशब्दस्यापि पाठः वर्तते। अतः अत्र अनुप्रासः अपि दृश्यते, वृत्त्यनुप्रासः दृश्यते। इति कारणेन अत्र शब्दालङ्कारः अपि अस्ति, अर्थालङ्कारः अपि अस्ति। अधिक अलङ्कारः अर्थालङ्कारः, अर्थम् आश्रित्य वर्तते। शब्दालङ्कारः इत्युक्ते शब्दम् आश्रित्य, जगत् जगत् इति शब्दम् आश्रित्य यः अलङ्कारः सः शब्दालङ्कारः। उभयोः अत्र दर्शनात् अत्र संसृष्टिः अलङ्कारः अपि वर्तते। अस्तु, तर्हि अस्मिन् पद्ये वंशस्थं छन्दः वृत्तमस्ति, अधिकः अलङ्कारः, संसृष्टिः अपि अलङ्कारः। एवं सामान्य व्याख्यानं पूर्णतां याति अस्य श्लोकस्य। अस्तु, अस्मिन् श्लोके तत्र व्याकरणदिशा पश्यामः चेत् तत्र सन्धिस्थलानि अपि सन्ति। जगत् जगन्निवासः, अत्र सन्धिः अस्ति। कः सन्धिः? केवलं जस्तुं श्चुत्वमस्ति, श्चुत्वमस्ति। वसन्ददर्शावतरन्तं सवर्णदीर्घसन्धिः। अम्बराद्धिरण्यगर्भाङ्गभुवम्, अत्र कः सन्धिः? अम्बराद्धिरण्यगर्भाङ्गभुवम्। अस्तु, जस्त्वं तु अस्ति, अन्यत् किमस्ति? हिरण्यगर्भाङ्ग, हकारः अस्ति खलु तस्मिन् शब्दे। अत्र पश्यन्तु किं लिखितमस्ति? धीरण्य। पूर्वसवर्णः, पूर्वसवर्णः हकारस्य पूर्वसवर्णः भवति। तर्हि हिरण्यगर्भात् इत्यस्य धीरण्यगर्भाङ्गभुवम् इति जातम्। अस्तु, अकारः धकारः भवति। आम्, अस्तु, तर्हि एवं प्रथमः श्लोकः। द्वितीयश्लोकस्य वाचनं कः करिष्यति? पठन्ति वा? आम्, तत्र क्विप् प्रत्ययः अस्ति। तत्र कृत् प्रत्यय, वयं कृत् प्रत्ययान् परिचिनुमः खलु। तत्र यथा तव्यत्, तव्यः, तः, तवतु इत्यादि कृत् प्रत्ययाः सन्ति। तथैव अन्येपि क्विप्, क्विन्, यत्, ण्यत् एतादृशाः कृत् प्रत्ययाः सन्ति। अस्तु, अत्र क्विप् इति कृत् प्रत्ययः वर्तते। अङ्गभूः इति। अङ्गभूः इति किमस्ति? अङ्गात् भवति इति अङ्गभूः। कर्तरि अर्थे क्विप् प्रत्ययः भवति। अङ्गभूः, भू इति धातुः वर्तते। क्विप् प्रत्ययस्य वैशिष्ट्यं किम् अस्ति? प्रत्ययः आयाति, कृदन्तत्वं सम्पादयति,
परन्तु प्रत्ययस्य किमपि स्वरूपं तत्र न अवशिष्यते। सर्वापहारी लोपः इति वदामः। किं वदामः? सर्वापहारी। ककारः, वकारः, इकारः, पकारः, चत्वारः वर्णाः सन्ति, चत्वारः अपि गच्छन्ति। अस्तु, तथापि कृत् प्रत्ययः आसीत् इति कारणेन तस्य कृदन्तत्वं सम्पादयन्ति। कृदन्तस्य फलं किमस्ति? यत् कृदन्तं भवति तत् नाम भवति, प्रातिपदिकं भवति, तेन सप्तसु विभक्तिषु रूपाणि भवन्ति। अत्र अङ्गभूः, अत्र अप्रिक्तस्य वकारस्य लोपः। तत्र प्रथमं पकारः गच्छति, क्रमः अयमस्ति। प्रथमं पकारः गच्छति, इत्संज्ञकः, तदनन्तरं ककारः गच्छति, ककारस्य अपि इत्संज्ञा कवर्गः। इकारः सहायतार्थम् आगतवान्, स्वः गच्छति, स्वरः, स्वरवर्णः। वकारः अवशिष्टः, तस्य वेरप्रिक्तस्य इत्यनेन लोपः भवति। अप्रिक्तम् इति, अप्रिक्तम् इति पाणिनीया संज्ञा अस्ति प्रत्ययस्य। के प्रत्यये केवलम् एकः एव वर्णः प्रत्ययरूपेण यदि दृश्यते चेत् अप्रिक्तम् इति संज्ञां प्राप्नोति। क्विप् इति प्रत्ययः पकारस्य इत्संज्ञा भवति, ककारस्य अपि इत्संज्ञा। इकारः स्वराणां प्रयोगः व्यञ्जनस्य स्वरसाहाय्यं विना उच्चारणं न सम्भवति, अतः स्वरस्य प्रयोगः अस्ति तत्र, उच्चारणार्थम् एव इति वदन्ति आचार्याः। सोऽपि गच्छति, वकारः अवशिष्टः, तस्य लोपः, अप्रिक्तम् इति संज्ञा प्रथमं, तदनन्तरं लोपः भवति। किम्? यदि ह्रस्वः अस्ति, यदि स्वरः तत्र धातौ यदि ह्रस्वस्वरः अस्ति, यथा विश्वजित् इति पदमस्ति। किं पदमस्ति? विश्वं, विश्वं जयति इति विश्वजित्। तर्हि अत्र विश्वम् इति उपपदपूर्वक जि धातोः क्विप् प्रत्ययः, अत्रापि क्विप् प्रत्यये सति क्विप् इति सर्वोऽपि गच्छति। तदनन्तरं यथा वयं ल्यप् भवति खलु, ल्यप् अनन्तरं किं कुर्मः? यदि तत्र ह्रस्वस्वरः श्रूयते चेत् तुक् कुर्मः। यथा संस्तुत्य भवति, संस्तुत्य, अत्र कः धातुः, कः प्रत्ययः? स्तु धातुः। सम् उपसर्गपूर्वक ष्टुयस्तुतौ संस्तु इति धातुः। त्वा त्वा प्रत्ययस्य स्थाने ल्यप् आदेशः य भवति, संस्तु य। तु इति उकारः ह्रस्वः इति कारणेन अग्रे व्याकरणविषयः पित् इति वदामः, अस्तु। इति कारणेन तत्र तुक् मध्ये तकारः आगच्छति, संस्तुत्य इति भवति। तथैव क्विप् प्रत्ययः यत्र क्रियते तत्र यदि धातौ ह्रस्वस्वरः अस्ति चेत् वयं तुक् नाम अन्ते तकारं योजयितुं शक्नुमः। अत्र अङ्गभूः, भू इति किमस्ति? दीर्घस्वरः अस्ति, अतः तुक् न भवति। विश्वजित् इत्यत्र तुक् भवति, कारणं तत्र जि इति इकारः ह्रस्वस्वरः, अस्तु। यत्र कुत्रापि क्विप् भवति ह्रस्वस्वर संदर्भे वयं तुक् कर्तुं शक्नुमः, अस्तु। अङ्गभूः इति अस्ति, तत्र ऊकारान्त शब्देषु अन्येपि शब्दाः सन्ति। एकं शब्दं वदन्तु ऊकारान्त शब्दस्य। दीर्घ उकारान्त। वधूः स्त्रियाम् अस्ति। ह्रस्व उकारः। श्मश्रु नपुंसकलिङ्गे, श्वश्रु स्त्रीलिङ्गे, अस्तु। सामान्यतया तत्र कटप्रूः इति एकः प्रयोगः अस्ति, दीर्घ ऊकारान्त पुल्लिङ्ग शब्दस्य। खलपूः, कटप्रूः इति, अस्तु। खलं पुनाति इति खलपूः। तत्र खलपूः, खलप्वौ, खलप्वः इति प्रयोगः भवति। तद्वत्
अङ्गभूः अङ्गभ्वौ अङ्गभ्वः इति न भवति, न भवति। तत्र केवलं भू अस्ति चेत् तत्र यण् मास्तु, तत्र उवङ् इति कञ्चन आदेशं कुर्मः, तेन अङ्गभुवम् इति अस्ति, नो चेत् अङ्गभ्वम् इति भविष्यति। यण् माध्यमेन अङ्गभ्वं, द्वितीया एकवचनं किं भविष्यति? अङ्गभ्वम्। अत्र अङ्गभुवम् इति उवङ् इति कश्चन आदेशः वर्तते। अस्तु, अङ्गभुवम्। अस्तु, भूः भूमिवाचकः भूशब्दः स्त्रियाम्। अत्र अङ्गात् भवति इति अर्थे अङ्गभू इति शादितः। स्वयंभूः अपि यथा अङ्गभूः तथैव स्वयंभूः स्वयंभुवौ स्वयंभुवः इति। भू अस्ति चेत् तत्र यण् न भवति, उवङ् भवति इति अस्ति। एवमेव इकारान्तेषु पश्यामः चेत् सुधी इति शब्दः अस्ति खलु, सुधी इति शब्दः, सुधी शब्दे अपि तत्र यण् न भवति। सुधीः सुध्यौ सुध्यः इति न भवति, किं भवति? सुधियौ सुधियः, इयङ् भवति, तत्र इय इति भवति। भेदः कः? यदि यण् तर्हि केवलं यकारः श्रूयते, इयङ् कुर्मः चेत् इय इति श्रूयते, स्वरः अपि तत्र भवति। अयं भेदः। अस्तु, तर्हि प्रथमाविभक्तौ अङ्गभुवः कथं? अङ्गभुवौ अङ्गभुवः अङ्गभुवः इति। आम्, अस्तु। ददर्श इति लिट् लकारस्य प्रयोगः कृतः, कदाचित् ददर्श इति लिट् लकारस्य प्रयोगः कुत्र क्रियते? परोक्षभूते, भूतकालः अस्ति परन्तु अक्षणः परम् अस्ति, तर्हि परोक्षभूते प्रयोगः क्रियते। अस्तु, ततः परं द्वितीयश्लोकः। अस्तु, द्वितीयश्लोके द्वितीयश्लोकस्य वाचनं कुर्वन्तु। हरिः श्रियः पतिः हरिः मुनिं ददर्श इत्येव उक्तवान् प्रथमपद्ये। कीदृशं मुनिं ददर्श इति मुनेः वैशिष्ट्यं बोधयितुम् अयं श्लोकः अस्ति। अस्तु, प्रायः 7 श्लोकैः मुनेः तात्पर्यं वदति अग्रे। अस्तु, गतं तिरश्चीनमनूरुसारथेः प्रसिद्धमूर्ध्वज्जलनं हविर्भुजः पतत्यधोधाम विसारि सर्वतः किमेतदित्याकुलमीक्षितं जनैः। अत्र क्रियापदं किमस्ति? तिङन्तं पतति। अस्तु, पतति, किं पतति? धाम, नारदस्य प्रयोगः अत्र नास्ति। धाम पतति, कुत्र पतति? अधः पतति। धाम अतः अधः पतति। कथं पतति? विसारि, सर्वतः विस्तृतं, तस्य प्रकाशः सर्वत्र दृश्यते, तादृशं धाम। अस्तु, अधः पतति इति कैः दृष्टं, कैः ईक्षितं? जनैः ईक्षितं। किमेतत् इति आकुलम् ईक्षितं जनैः। अस्तु, धाम इत्युक्ते धाम शब्दस्य बहवः अर्थाः सन्ति। तत्र वासस्थानं, गृहम् इति बहवः अर्थाः। अत्र प्रकाशः इति, तेजः इति अर्थः। अस्तु, तर्हि तेजः यद् अस्ति, अग्निरूपेण तेजः अस्ति, सत्यम्। अग्निरूपं तेजः उपरिष्टात् अधः आगच्छति वा अधस्तात् उपरि गच्छति? अधस्तात् उपरि गच्छति। अन्यत् तेजः सूर्यस्य
तिर्यक् तिर्यक् गतिः भवति, एवं गच्छति। तर्हि एतद् धाम अस्ति, परन्तु सूर्यस्य इव गतिः अपि नास्ति, हविर्भुजः इव गतिः अपि नास्ति। हविर्भुजः गतिः अधस्तात् उपरि भवति, अग्निः तथा गच्छति। हविर्भुक् इत्युक्ते अग्निः। यः सूर्यः, सूर्यस्य अत्र विशिष्टं विशेषणम् अस्ति, अनूरुसारथेः इति सूर्यः, सारथिः सूर्यः, अनूरुसारथिः इति सूर्यः। अनूरुसारथेः गतं, गतं नाम गतिः, अनूरुसारथेः गतिः कीदृशी? तिरश्चीन, तिरश्चीना गतिः भवति। हविर्भुजः गतिः ऊर्ध्वज्वलनं भवति। तर्हि कीदृशम् एतत् तेजः? तिरश्चीनमपि नास्ति, ऊर्ध्वगतमपि नास्ति इति जनैः आकुलम् ईक्षितम्, आश्चर्यम् ईक्षितम्। अस्तु, नारदः अवतरन् अस्ति, अतः अधः अतः आगच्छति। आगच्छति। प्रकाशः अस्ति, परन्तु सूर्यस्यापि नास्ति, अग्नेः अपि नास्ति। किमपि विचित्रम् एतत् तेजः इति ते आकुलतया पश्यन्ति जनाः। अस्तु, तर्हि अधुना वयम् अन्वयं कुर्मः चेत् कथं भवति? अनूरुसारथेः गतं तिरश्चीनं भवति, हविर्भुजः गतं ऊर्ध्वज्वलनं गतं भवति इत्यस्य स्थाने प्रसिद्धम् इति योजयामः उभयत्र। अनूरुसारथेः गतं तिरश्चीनं प्रसिद्धं, हविर्भुजः गतं ऊर्ध्वज्वलनं प्रसिद्धं, परन्तु एतत् सर्वतः विसारि धाम अधः पतति। एतत् किम् इति जनैः आकुलम् ईक्षितम्। अस्तु, तत्र आकुलं नाम आकुलीभूय किम् अस्ति इति सम्भ्रमपूर्वकं। किं महोदय? अस्तु, न नपुं तत्र धाम इति नपुंसकलिङ्गी अस्ति खलु, अतः विसरति प्रसरति यदा वदामः खलु तद्वत्। आम्, अस्तु, अत्र वदामि। अस्तु, सूर्यस्य विशेषणम् अस्ति अनूरुसारथिः। सूर्यस्य सारथिः कः? अरुणः। अरुणः कीदृशः अस्ति? अनूरुः अस्ति, गरुडस्य भ्राता। अनूरुः अस्ति, अनूरुः सारथिः यस्य, सः अनूरुसारथिः। एतदेव वैशिष्ट्यमस्ति माघस्य, साक्षात् न वदति साक्षात् न वदति। तत्र अस्य अपरं वैशिष्ट्यं किम् अस्ति? नवसर्गगते माघे नवशब्दो न विद्यते। तत्र सर्वेपि नूतनशब्दाः एव प्रयुज्यन्ते। एकवारं प्रयुक्तं चेत् प्रायः तस्य शब्दस्य पुनः प्रयोगं न करोति, तादृशं वैचक्षण्यम्। अत्र अनूरुसारथेः इति तत्र शब्दस्य प्रयोगेनैव वयं ज्ञातवन्तः। साक्षात् सूर्यस्य इति कथनस्य स्थाने अनूरुसारथेः। तर्हि अनूरुः इति शब्दस्य कः अर्थः? न ऊरु इति वक्तुं न शक्नुमः। कथं वक्तव्यम्? अविद्यमानौ, अविद्यमाने ऊरु यस्य। कः समासः अयं? बहुव्रीहि, नय बहुव्रीहिः अस्ति। यदा नय बहुव्रीहिं कुर्मः विद्यमानपदस्य लोपः भवति। अस्तु, अग्रे ऊरुः इति अजादिशब्दः, स्वरवर्णः आदौ अस्ति, अतः अन् मध्ये नकारः आगच्छति। अस्तु, अनूरुः अरुणः, अनूरुः सारथिः यस्य इति अनूरुसारथिः इति अस्ति। अस्तु, अनूरुसारथिः,
ऊरु शब्दः स्त्रियाम् अस्ति, प्रायः पुल्लिङ्गे अस्ति। रूपे भेदः न भवति, तद् यद् उभयथापि प्रयोक्तुं शक्नुमः। अस्तु, पुल्लिङ्गे परन्तु यदा ऊरु शब्दान्ताः भवन्ति तेषां स्त्रियामपि प्रयोगः, न जाने किमर्थं तादृशी स्मृतिः ऊरु शब्दस्य स्त्रियाम् अपि प्रयोगः अस्ति वा कुत्रचित्, पश्यामः। अविद्यमानौ ऊरु यस्य सः अनूरुः। अस्तु, अत्र आम्, धामन् इति नकारान्तशब्दः, तेजः इति अर्थः। अत्र तेजः इति अर्थः अस्ति। धाम शब्दस्य अन्येपि अर्थाः भवन्ति। गृहं, वासस्थान, तत्र अमरकोशे किं महोदय? गृहम् इति प्रयोगः भवति। अत्र गृहम् इति अर्थः नास्ति। अत्र किं यज्ञोपवीतस्य कृतेपि धाम शब्दस्य प्रयोगः भवति। अस्तु, अत्र टीकाकारैः लिखितं स्यान्न वा पश्यामि। तत्र धाम शब्दस्य आम्, धाम रश्मौ गृहे देहे स्थाने जन्म प्रभावयोः इति हेमचन्द्रः। हेमचन्द्रकृत कोशे धाम शब्दस्य रश्मि इत्यपि अर्थः, गृहम् इत्यर्थः, देहः, स्थानं, जन्म, प्रभावः। अस्तु, एते अर्थाः सन्ति। अस्तु, अत्र अयम् एतत् धाम सर्वतः विसारि, सर्वतः आच्छादयत्, एतत् धाम अधः पतति। एतत् किं वस्तु एतत् भवेत् इति सर्वैः आकुलम् ईक्षितम्। अस्तु, आकुलतया ईक्षितम्। अत्र सर्वैः ईक्षितम् इति तात्पर्यम्। आम्, सर्वैः ईक्षितम्, तत्र दृष्टम् इति तात्पर्यम्। अत्र तत्र प्रकारद्वयेनापि तत्र तात्पर्यं कर्तुं शक्नुमः। जनैः ईक्षितम् एकं, तत्र भावे तप् प्रत्ययः भवति सामान्यतया। उपरि जनैः ईक्षितम्, उपरितन श्लोके यदि अन्वयं कुर्मः चेत् जनैः ईक्षितं ददर्श। एतद् धाम कीदृशम्? अधः पतति, सर्वतः विसारि अधः पतति। एतद् धाम मुनिरूपं भगवान् ददर्श। कीदृशं? जनैः आकुलम् ईक्षितम्। अन्ये ये जनाः सन्ति ते आकुलतया पश्यन्तः सन्ति, तैः ईक्षितम् एतं भगवान् श्रीहरिः ददर्श। एवमपि अन्वयं कर्तुं शक्नुमः। अस्तु, सत्यं भगिनी, सत्यं। नान्त प्रातिपदिकम् अस्ति। अस्तु, अणिनि प्रयोगः, अणिनि प्रत्ययः। अणिनि इति तत्र स्थण्डिलशायी, उष्णभोजी इत्यादि प्रयोगाः सन्ति। उष्णं भुङ्क्ते तच्छीलम् इति अर्थे तत्र यदा अणिनिः भवति, अणिनि प्रत्यये सति तत्र वृद्धि आदि गुणादि कार्याणि भवन्ति। अस्तु, तर्हि श्री इति धातुः वस्तुतः श्री ऋकारान्तः, तत्र अणिनि प्रत्ययः अस्ति इति कारणेन ऋकारस्य वृद्धिः सार् इति भवति, आर् भवति। तेन विसार इन् विसारिन् इति जायते। अस्तु, अस्तु, तर्हि अत्र श्लोकस्यार्थः सरलः एव। अत्र संशयालङ्कारः
भावे गमनम् इति गत इति अर्थे अत्र भावे विशेषणं प्रसिद्धं तत्र गतं प्रसिद्धम् अस्ति कस्य गतम् अनूरुसारथेः गतं तिरश्चीनं प्रसिद्धम् अस्ति इति एकं वाक्यम् विसरति इति किं किं महोदय गुणशब्दवत् रूपाणि चलन्ति सत्यम् आम् तत्र त्रिषु लिङ्गेषु भवितुम् अर्हति महोदय आम् गुणिन् शब्दः गुणिन् प्रातिपदिकम् अपि त्रिषु लिङ्गेषु भवितुम् अर्हति यदि पुल्लिङ्गे अस्ति चेत् गुणी स्त्रियाम् अस्ति चेत् गुणिनी नपुंसकलिङ्गे एतत् कुलं गुणि अस्ति तर्हि गुणि इत्येव प्रयोगः भवति खलु तद्वत् अत्रापि त्रिषु लिङ्गेषु भवति अस्तु अत्र सर्वङ्कषाकारः किं लिखति तिरश्चीनं तिर्यग्भूतम् अस्तु आम् एतत् किं लिखति सकर्मकात् अपि अविवक्षिते कर्मणि भावेक्तः इति लिखति सकर्मकात् अविवक्षिते कर्मणि भावेक्तः त्रयः प्रयोगाः भवन्ति खलु कर्तरि प्रयोगः कर्मणि प्रयोगः भावे प्रयोगः कर्तरि प्रयोगः जानीमः कर्मणि प्रयोगः यदि कर्म अस्ति चेत् कर्मणि प्रयोगः कर्म नास्ति चेत् भावे प्रयोगः सामान्यतया अवगन्तुं वयं प्रारम्भे किं वदामः यः सकर्मकः धातुः तस्मात् कर्मणि प्रयोगः भवति यः अकर्मकः धातुः तस्य भावे प्रयोगः इति वदामः परन्तु अकर्मकस्य परिभाषा काचित् भिन्ना अस्ति तत्र अकर्मकः इत्युक्ते अविद्यमानं कर्म यस्य सः अकर्मकः अकर्मकः इत्युक्ते नास्ति कर्म यस्य अथवा यस्मिन् यस्मिन् कर्मपदं नास्ति सः अकर्मकः भवति कर्मपदस्य अभावः एकं तु धातुः अकर्मकः एव अस्ति इति कारणेनापि भवितुम् अर्हति अथवा अविवक्षातः अपि तत्र कर्मपदस्य प्रयोगः नास्ति चेत् तत्र अपि अकर्मकः धातुः मन्यते अस्तु अकर्मकः धातुः इत्युक्ते यत्र कर्म पृथक्तया नास्ति सः अकर्मकः धातुः इति सामान्य नियमः यत्र कर्मणः प्रयोगः नास्ति कर्म भवितुम् अर्हति परन्तु अधुना विवक्षा नास्ति अविवक्षातः प्रसिद्धेरविवक्षातः कर्मणो कर्मिका क्रिया कर्मणः प्रसिद्धं कर्म प्रसिद्धम् एव अस्ति कथनस्य आवश्यकता नास्ति प्रसिद्धिकारणात् कर्मणः प्रयोगं न कुर्मः क्रिया कथनेन स्वतः एव कर्म तत्र आयाति अविवक्षातः विवक्षा नास्ति अस्तु तत्कारणात् अपि अकर्मिका क्रिया भवति अस्तु अतः अत्र तत्र ईक्षते इति किमस्ति ईक्षते ईक्षते किमस्ति सकर्मक धातुः किमपि ईक्षते कर्म भवति तत्र परन्तु अत्र भावेक्तः इति उक्तं तर्हि सकर्मक धातोः भावेक्तः कथं भवितुम् अर्हति इति चेत् अधुना जनैः ईक्षितम् अत्र किमस्ति तत्र कर्मणः अविवक्षात् कृता चेत् भावेक्तः प्रत्ययः इति वक्तुं शक्नुमः अवगतवन्तः वा यथा मया पुस्तकं पठ्यते मया पुस्तकं पठितम् इति अस्ति तत्र पुस्तकं न वदामः मया पठितम् इति भावे प्रयोगः अपि भवितुम् अर्हति इति तात्पर्यम् अस्तु अतः अत्र सर्वङ्कषाकारः मल्लिनाथः तथा वदति अत्र अकर्म भावे अपि कर्म कर्तुं क्षम्यतां तप्रत्ययं कर्तुं शक्यते अथवा केचित् कर्मणि क्तान्तं कृत्वा ईक्षितं मुनिं ददर्श यथा मया पूर्वम् उक्तम् आसीत् खलु
उपरि ददर्श इति क्रियया सह यो अन्वयं कुर्मः चेत् जनैः ईक्षितः मुनिः कर्मणि प्रयोगः जनैः ईक्षितं मुनिं ददर्श कर्मणि तप्रत्ययम् अपि कर्तुं शक्नुमः उभयथा अस्ति स्पष्टं वा अस्तु कर्मपदं यदि न वदामि चेत् सर्वे धातवः अपि अकर्मकधातवः भवितुमर्हन्ति यदा कदापि अहं कर्मं त्यक्त्वा वाक्ये वदामि चेत् तदानीं यत्किमपि धातुं स्वीकुर्मः चेत् तदपि कर्मकः भवितुमर्हति पठति धातुः भवति पठ धातुः अकर्मकः परन्तु अहं मम विवक्षा अस्ति अहं न उक्तवान् वाक्ये तदानीम् अकर्मकः अभवत् एवमेव तदानीं केवलं सर्वे धातवः अपि यदि वयं आम् कर्मपदं त्यक्त्वा वदामः चेत् अकर्मकः भवति आम् अयं नयः अस्ति तत्र गतिबुद्धिप्रत्यवसानार्थ शब्दकर्मा कर्मकाणाम् अणिकर्ता सणौ इति एकं सूत्रम् अस्ति एतत् सूत्रं कदा प्रयुज्यते यदा अणिजन्तप्रयोगः भवति खलु अणिजन्तप्रयोगे अहं पठामि अध्यापकः मां पाठयति माम् इति अस्ति खलु तत्र द्वितीया भवति कुत्रचित् द्वितीया भवति कुत्रचित् तृतीया भवति कुत्रचित् तृतीया भवति तत्र क्री धातोः योगे विकल्पेन प्रयोगः क्रियते क्री धातुः अस्ति चेत् भृत्येन कर्म कारयति अथवा भृत्यं कर्म कारयति ऋक्रोरन्यतरस्याम् इति अस्ति अस्तु तर्हि यदा अणिजन्तप्रयोगः तदा अणिजन्तावस्थायाः कर्तुः द्वितीयां सम्पादयितुं तत् सूत्रम् अस्ति तस्मिन् सूत्रे अकर्मकपदम् आयाति गतिबुद्धिप्रत्यवसानार्थ शब्दकर्म अकर्मकाणाम् अणिकर्ता सणो तर्हि तत्र अकर्मकपदस्य व्याख्यानावसरे तत्र अविवक्षितं कर्म यत्र अस्ति सोपि अकर्मकत्वेन गृह्यते इति अस्ति तत्र परन्तु सर्वदा तत्र परिशीलनं नाम लज्जा सत्ता स्थिति जागरणं वृद्धि क्षय भय जीवित मरणम् एतादृश धात्वर्थाः एतादृश अर्थान् धातून् अकर्मकत्वेन स्वीकुर्मः यस्य पृथक् उल्लेखः कर्मणः पृथक् उल्लेखः न भवति परन्तु सामान्यतया तत्र व्यवहारे तु यत्र कर्मणः प्रयोगः नास्ति तेषामपि धातूनाम् अकर्मकत्वेन तत्र भावे प्रयोगं कर्तुं शक्नुमः अत्रापि अस्ति विवादः परन्तु उभयथापि मतमस्ति आम् तत्र हविर्भुजः इति अस्ति हविर्भुजः इत्युक्ते अग्निः हविः भुनक्ति धातुः भुज धातुः अस्ति अत्रापि क्विप् प्रत्ययः हविः भुङ्क्ते इति हविर्भुज इति भवति हविर्भुज तत्र प्रातिपदिकं हविर्भुज प्रथमा एकवचने किं भवति भुक् भवति हविर्भुक् हविर्भुजः इति षष्ठी एकवचनरूपं वर्तते अस्तु अस्तु तर्हि अत्रापि छन्दः तदेव अस्तु अग्रे अपरः श्लोकः अस्ति सोऽपि नारद विषये अधुना तत्र नारद इति नामोल्लेखं करोति उपरितन श्लोके नासीत् अधुना अस्ति अस्तु किं यथा जनैः संशयः कृतः तथा हरिणा न नाम जनैः आकुलम् ईक्षितं हरिणा आकुलम् ईक्षितं न वा नाम हरेः सन्देहः आसीत् न वा अयं कः अथवा एतद् धाम किम् इति सन्देहः तस्य आसीत् न वा इति तत्र कवेः कल्पना अस्ति अस्तु हरिः तु सर्वज्ञः सर्वं जानात्येव परन्तु स्वदिशा लिखति अत्र कविः जयस्त्विषामेत्यवधारितं पुरा
ततः शरीरीति विभाविताकृतिं विभुर्विभक्तावयवं पुमानिति क्रमादमुं नारद इत्यबोधि सः। अत्र कर्तृपदं किम् अस्ति? कर्तृपदं सः, अबोधि इति क्रियापदम्। अस्तु, अबोधि इति क्रियापदं। कः लकारः? लुङ् लकारः। अस्तु, अत्र लुङ् लकारः अस्ति, परन्तु अबोधि इति सामान्यतया तत्र चिण् प्रत्ययस्य प्रयोगः यदि कर्मणि प्रयोगः अस्ति चेत् तत्र भवति, परन्तु अत्र कर्तरि प्रयोगः अस्ति तथापि चिण् अस्ति। तत्र दीप जन बुध पूरि तायि प्यायि भ्योन्यतरस्याम् इति एकं सूत्रम् अस्ति। अस्तु, तत्र कर्तरि प्रयोगेपि तत्र किं भवति? चिण् भवति, नाम अग्रे अन्ते यः इकारः श्रूयते स एव। अस्तु, अबोधि नाम अवबुद्धवान्। किं? नारदः इति सः अबोधि। सः कः? तेदादयः पूर्वपरामर्शिनः भवन्ति। तर्हि सः विभुः। सः विभुः नारदः इति अबोधि। कथम् अबोधि? पुरा प्रथमं तु किम् अवधारितं? चयस्त्विषां, त्विषां चयः इति अवधारितं। पुरा प्रथमं किम् अवधारितं भगवता? अयं त्विषां चयः। त्विट् इत्युक्ते ज्योतिः, प्रकाशः, तेषां नाम प्रकाशस्य पुञ्जः इति तात्पर्यं। समूहः, चयः नाम समूहः। त्विषां चयः इति पुरा अवधारितं। ततः तदनन्तरं विभाविताकृतिं शरीरि इति अवधारितं। न, त्विषां चयः नास्ति, कश्चन शरीरी अस्ति, विभाविताकृति। विभाविताकृतिः, यस्य आकृतिः स्पष्टा अस्ति, नाम दूरतः पश्यामः चेत् तत्र तर्कसङ्ग्रहं पठितवन्तः? तर्कसङ्ग्रहं भवन्तः कदाचित् श्रुतवन्तः वा? दर्शनं स्थाणुर्वा वृक्षो, स्थाणुर्वा पुरुषो वा इति आगच्छति खलु तत्र। आम्, दूरतः पश्यामः चेत् स्थाणुर्वा पुरुषो वा इति भवति। किञ्चित् समीपं तत्र प्राप्नुमः चेत् न, स्थाणुः तु नास्ति, पुरुषः एव अस्ति इति। यथा अङ्गप्रत्यङ्गादीनां किञ्चित् तत्र स्पष्टतया अवलोकनं जायते। ततोपि समीपं गच्छामः चेत् ओ अयं तु जनः मया परिचितः एव, अथवा कदाचित् न दृष्टः अपि इति भवति। अस्तु, अत्रापि भगवता एवम् एव तत्र नारदः अयं नारदः इति अबोधि। प्रथमं किम् अवधारितं? त्विषां चयः। यतः सर्वतः विसारी धाम अधः पतति इति आसीत् खलु, तर्हि त्विषां चयः इति पूर्वम् अवधारितं, निश्चितम् आसीत्। किञ्चित् समीपं यदा देवर्षिः नारदः प्राप्तवान् अधः पतनसमये, तर्हि ओ न न न, तथा तु नास्ति, विभाविताकृतिं शरीरि अस्ति। विभाविता आकृतिः यस्य सः, अत्र विभाविताकृतिम् इति नपुंसकलिङ्गे अस्ति, विभाविताकृतिं शरीरि इति अवधारितं। पूर्वं त्विषां चयः इति अवधारितं, तदनन्तरं विभाविताकृतिं शरीरि इति अवधारितं, निश्चितम्। अयं तु कश्चन देहवान् एव अस्ति इति। तदनन्तरं विभुः विभक्तावयं पुमान् इति अमुं नारद इति अबोधि सः। यदा सः किञ्चित् समीपम् आगतवान्, तर्हि तस्य अवयवानि विभक्ततया नाम स्पष्टतया दृग्गोचराणि अभवन्। तेन ओ अयं तु नारदः इति अमुम् इत्यस्य विशेषणं। ततः शरीरि इति विभाविताकृतिं
दृष्टवान्। तदनन्तरं विभक्तावयवम् अमुम् अयं पुमान् इति नारदः इति अबोधि सः। अस्तु, एवम् अन्वयः अस्ति। एकवारं पुनः वदामि। अत्र निर्विकल्पक सविकल्पक भेदौ स्तः खलु प्रत्यक्षस्य। प्रत्यक्ष तत्र ज्ञानं भवति खलु, प्रत्यक्षम्, अनुमितिः, उपमितिः, शाब्दम् इति। अस्तु, तर्हि प्रत्यक्ष ज्ञानं कीदृशं भवति? इन्द्रियकरणकं भवति। इन्द्रियसन्निकर्षजन्यं ज्ञानं प्रत्यक्षं। तर्हि इन्द्रियसन्निकर्षजन्य ज्ञानं प्रत्यक्षं तु अस्ति, परन्तु तदपि द्विविधं, निर्विकल्पक सविकल्पक भेदेन। सविकल्पकं प्रत्यक्षं, निर्विकल्पकं। निर्विकल्पकं प्रत्यक्षं इत्युक्ते अस्ति किञ्चित् इति ज्ञानं। सविकल्पक प्रत्यक्षम् इत्युक्ते ओ अयं तु सः एतादृश विभाविताकृतिमान् अथवा विभक्ताङ्गवान् अयम् इति यदा निर्धारणं भवति, अयं तु देवदत्तः अस्ति, प्रसिद्धम् उदाहरणम्, अयं तु देवदत्तः अस्ति, ओ इदं तु पुस्तकम् अस्ति, इयं पुस्तिका अस्ति इति सविकल्पक ज्ञानम् अस्ति। अत्र प्रथमं किं भवति? भगवतः निर्विकल्पक ज्ञानं भवति। निर्विकल्प प्रथमं तु त्विषां चयः इति स्थाणुर्वा पुरुषो वा इति ज्ञानं नासीत्। किञ्चित् समीपम् आगच्छति चेत् विभाविताकृतिं पश्यति, अयं शरीरी इति सः अवधारितवान्, इत्युक्ते निर्विकल्पक प्रत्यक्षम्। तदनन्तरम् अमुं नारदः इति सः अबोधि, एतत् किम् अस्ति? सविकल्पक प्रत्यक्षम् अस्ति। अस्तु, तर्हि अत्र देहवान् अयं पतति न तु तेजः इति सः यदा ज्ञातवान्, किञ्चित् सामीप्यात् विभक्तावयवम् विभक्तावयवम् इत्युक्ते देवर्षेः नारदस्य तत्र उपरि जटाः सन्ति, श्मश्रु इत्यादिकम् अस्ति, वीणादिकम् अपि कदा धरति। एवं विभक्तावयवम् अमुं सः अबोधि। किं रूपेण अबोधि? ओ नारदः अयम् इति अबोधि, एवम् अस्ति। अस्तु, अत्र व्याख्याकारः किं लिखति इति चेत्, विभुर्वस्तुतत्वावधारण समर्थः सः हरिः। नाम आश्चर्यमस्ति, तत्र विशेषणस्य प्रयोगः अस्ति विभुः। कः अबोधि? विभुः, यः व्यापकः अस्ति, सर्वं जानाति, सः वस्तुतत्वावधारण समर्थः, सर्वज्ञः सः इति तात्पर्यं। प्रथमं तुषां चयः इति तेजःपुञ्जमात्रत्वेन विनिश्चितं, ततः प्रत्यासन्ने सति विभाविता विमृष्टा आकृतिः संस्थानं यस्य, नाम यस्य आकृतिः स्पष्टा परिलक्ष्यते तादृशं ज्ञातवान्। तदनन्तरं विभक्ताः विविच्य गृहीताः, नाम मुखं भिन्नं दृश्यते, हस्तौ भिन्नतया दृश्येते, एवं विभक्तावयवं नारदं सः ज्ञातवान्। क्रमात् पूर्वोक्त सामान्य विशेष ज्ञान क्रमेण एतं क्रमात् किमर्थं क्रमात् शब्दस्य प्रयोगः इत्युक्ते, प्रथमं सन्देहः, तदनन्तरं निर्विकल्पक प्रत्यक्षं, तदनन्तरं सविकल्पक प्रत्यक्षम् इति क्रमेण सः अबोधि इति कारणेन तथा क्रमात् इति पदस्य प्रयोगः वर्तते। अत्र यदा वयम् अबोधि इत्यस्य कर्मत्वेन पश्यामः चेत् किम् अस्ति? अमुम् अबोधि इति अस्ति। सः विभुः अमुं विभक्तावयवम् अबोधि। तर्हि यः विभक्तावयवः अस्ति सः नारदः एव खलु, नारदः एव खलु। तर्हि अमुम् इत्यत्र द्वितीया अस्ति, नारदः इत्यत्र द्वितीया किमर्थं नास्ति?
नारदम् अबोधि इति प्रयोगः स्यात् खलु? आम्। यदि तत्र इति शब्दस्य प्रयोगः न भवेत् तर्हि नारदम् अबोधि इति भवति। परन्तु इति इत्यनेन तत्र कर्म उक्तम्। अतः यदि कर्म उक्तं भवति चेत् तत्र द्वितीया न भवति। अस्य तात्पर्यं किम्? यत्किमपि वाक्यमस्ति तत्र यत् कर्मपदं भवति कर्मपदे द्वितीया विभक्तिः भवति। सूत्रमस्ति कर्मणि द्वितीया। किं सूत्रमस्ति? कर्मणि द्वितीया। परन्तु तस्य विशेषणमस्ति अनभिहिते अनुक्ते कर्मणि द्वितीया भवति। यदि कर्म उक्तं तर्हि द्वितीया न भवति। अहं पुस्तकं पठामि। अत्र पठ धातोः यह मिप् प्रत्ययः नाम यह तिङ् प्रत्ययः अस्ति कस्मिन् अर्थे? कर्तरि। कर्तरि अस्ति तर्हि कर्ता उक्तः भवति। कर्ता अर्थः तत्र उक्तः। कर्ता उक्तः चेत् कर्म अनुक्तं स्वतः। अतः अनुक्ते कर्मणि द्वितीया भवति। परन्तु यत्र कर्मणि अर्थे प्रत्ययः अस्ति कर्म उक्तं भवति। मया पुस्तकं पठितं। मया पुस्तकं पठितम्। अधुना पठ धातोः क्तौ प्रत्ययः कस्मिन् अर्थे? पठितं कर्मणि अर्थे। तप् प्रत्ययः कर्मणि अर्थे तर्हि कर्म उक्तं भवति। कर्म उक्तं भवति चेत् उक्ते कर्मणि द्वितीया न भवति, प्रथमा भवति। अस्तु? अतः मया पुस्तकं पठितम् इति भवति। अस्तु? तद्वत् अत्र नारदः इति अत्र किमर्थं प्रथमा अस्ति इति चेत् तत् यत् अव्ययम् अस्ति खलु इति इति निपातेन कर्म उक्तम् अस्ति। अत्र विभक्तावयवं नारदं नारदः इति अबोधि। तर्हि नारद शब्दे यत् कर्मत्वम् अस्ति तत् कर्मत्वम् इति निपातेन उक्तम्। अतः अत्र किं न भवति? द्वितीया प्रयोगः न भवति। तत्र कर्म कदा उक्तं भवति इत्यत्र सिद्धान्तकौमुद्यां तत्र तिङ्कृत् तद्धित समासैः इति अस्ति। तिङा यदा तिङ् प्रत्ययः क्रियते कृत् प्रत्ययः तद्धितः समासः यदा क्रियते तर्हि तैः कर्म उक्तं भवति चेत् तत्र प्रथमायाः प्रयोगः कर्मणि अपि इति नियमः। पश्चात् तत्र निपातेनापि इति वदति। निपातस्य उदाहरणम् एतत् अस्ति। निपातः इति। पुस्तकस्य नाम एव शिशुपालवधम् अस्ति। महा पठामि। आम् वक्तुं शक्नुमः। अस्तु। जुनीय महाकाव्य वधः इति एव शब्दः। वधम् इति तत्र आम् सम्यक् प्रश्नः। तत्र यद्यपि वधः इत्येव शब्दः परन्तु शिशुपालस्य वधः मया चिन्तितं शिशुपालस्य वधः यस्मिन् इति आधारेण तथा कर्तुं तत् काव्यं शिशुपालवधम् इति कर्तुं शक्नुमः। तत्र व्यधिकरण बहुव्रीहि भवत्येव। वधः यस्मिन् मुख्य विषयः यत्र स्वीकृतः तत् महाकाव्यं शिशुपालवधम्। रघूणां वंशः रघुवंशः इति तत्र तथा व्याख्यानमस्ति। रघुवंशः अपि प्रयोगः अस्ति। रघुवंशम् अन्यत्र सर्वत्र काव्येषु नपुंसकलिङ्गस्यैव प्रयोगः दृश्यते।
अभिज्ञानशाकुन्तलं तत्र किरातार्जुनीयं। किरातार्जुनीयं नैषधीय तत्र चरितम् एव अस्ति। किम् अस्ति तद् वस्तुतः किम् अस्ति अस्माकं विवक्षानुगुणम् इष्ट अर्थानुगुणं वयं तत्र वयं नाम आचार्याः तथा कुर्वन्ति। अस्तु आं विरोधाभासः भवति तत्र विरोधाभासः अलङ्कारः अस्ति। अन्यत् अत्र संशयः इति संशयोक्तिः अलङ्कारः अपि अस्ति। एतत् केवलं संशयालङ्कारः इति तत्र वदति। अस्तु अत्रापि छन्दः तु तदेव। अस्तु तदनन्तरं अस्माकं कुत्र प्रचलन् आसीत् चिन्तनं तृतीयः श्लोकः। अस्तु तर्हि नारद इति पदे अस्माभिः पठितम् अत्र कर्म उक्तम् अस्ति निपातेन कर्म उक्तम् अस्ति अतः द्वितीयायाः प्रयोगः न भवति प्रथमायाः प्रयोगः भवति। अस्तु विरामकालः सञ्जातः। अस्तु शरीरी इति पुनः शरीरी इति शरीरी इति तत्र निपातस्य प्रयोगः। अस्तु तत्र माघे मेघे गतं वयः इति अस्ति खलु बहु किमपि अस्ति। तर्हि अत्रैव विरमामः पुनः मध्याह्नात् परम्।